चैनल को सब्सक्राइब करें और नए पोस्ट पाने के लिए बेल आइकन दबाएं। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ओम
श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं
सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदः सर्वजनं मे वशमानय स्वाहा। चैनल को सब्सक्राइब करें और नए पोस्ट पाने के लिए बेल आइकन दबाएं।